ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः
सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः
शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु।
पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ॐ
ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु।
ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः
सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि
भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांतकारी भानुः शशि भूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा
ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तु।
ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः सर्वे ग्रहाः शांतकरा भवन्तुः। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशि भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनि राहु केतवः
सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः शशिभूमिसुतो बुद्धश्व च गुरुश्व च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरान्तकारी भानुः
शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्रीपुरांततारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु।
पारिभानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु। ब्रह्मा मुरारी स्त्री पुरांतकारी भानुः शशी भूमिसुतो बुद्धश्वच गुरुश्वच शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तकरा भवन्तु।